ಸರ್ವತ್ರ ಗೋವಿಂದ ನಾಮ ಸಂಕೀರ್ತನ ಗೋವಿಂದ ಗೋವಿಂದ ದಶಕಂ ಎಂಬತ್ತಿ ನಾಲ್ ಕ್ವಚಿತ ತಪನೋಪರಾಗ ಕಾಲೇ पुरि निदधृतवर्मकामसूनो यत्कुलमहिलावृतः सुतीर्थं समुपगतोऽसि समन्तपञ्चकाक्यं बहुतरजनताहिताय तत्र त्वमपि पुनन्विनिमज्यतीर्थयोऽयं वित्तराशिः सममिलता कुरु पाण्डवादिमित्रैः तव खलु दयिता जनैः समेता ध्रुपदसुधा त्वयि गाढभक्तिभारा तदुदित भवताहृदि प्रकारै अतिमुदे सममन्यभामिनीभिः तदनु च भगवन्निरीक्ष्य गोपान् अतिकुतुकादुभगं यमानयित्वा चिरतरविरहातुरङ्गरेकाः पशुभवदूसरसं त्वमन्द्वयासिः सबदि च भवदीक्षनोत्सवेन प्रमुषितमानकृतां निदम्बिनीनाम् अतिरसपरिमुक्तकञ्चुलीके परिचय हृद्यतरे புஜன்கலைபுன சமுபகைரியதிலம்பூதரி யித்ராசா லுராதி अभगतविरहव्यथास्तदाः रहसि विधाय ददात तत्त्वबोधं परमसुखचिदात्मगोहमात्मेत् उत यद्वा स्फुटमेव चेतसि सुकरसपरिमिश्रितो वियोगः

त्वयि सति किमिदं सुभान्तरैरे उरुहसितैरभियाजितस्तदासौ सुमहदियजने विदायमाने प्रमुदितमेत्रजने सहैव गोपाः यदुजनमहिता भवतनुशङ्करसम्पुरे बेजुः व्यभगमसमये समेत्य राधां तृडमुपगोह्य निरीक्ष्य वितत्केदां प्रमुदितहृदयपुरं प्रयादः भवनपुरेश्वर पाहि मां गदेभ्यः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्दा